ओम श्री महागणाधिपतये नमः। श्री महासरस्वत्यै नमः। श्री गुरुभ्यो नमः। हरिः ओम। अथ श्री महालक्ष्मी कवचम्। ओम अस्य श्री महालक्ष्मी कवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता श्री महालक्ष्मी प्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्मते। श्रीगुरुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटा ममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नायरूपिणी मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी बाहू द्वौ द्रविणी पातु करौ हरिवराङ्गना वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही शक्तिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता नखान् तेजस्विनी पातु सर्वाङ्गं करुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये कवचेनावृताङ्गानां जनानां जगदा सदा मातेव सर्वसुखदा भवत्वममरेश्वरी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामान्नवाप्नुयात्। इति श्रीब्रह्मपुराणे इन्द्रोपदिष्टं श्रीमहालक्ष्मीकवचं सम्पूर्णं। सर्वे जनाः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु। ॐ नमः शिवाय।